श्रीगुरुभ्यो नमः। हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः शृण्वन्नोतिभिस्सेदसादनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते दीनामभित्रयवतो गणेशाय नमः। सरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ भ्रातरग्निं भ्रातरिन्द्रगुं हवामहे भ्रातर्मित्रावरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातः सोमोदरुद्रगुं हुवेम भ्रातर्जितभगमुग्रगुं हुवेम वयं पुत्रमदिधेर्ष्यो विधर्थात् आर्द्रश्चिध्यं मन्यमानस्तुरश्चित् राजा सिद्ध्यं भगं वक्षेभ्य भगप्रणेधर्भगः सत्यराजः भगेमान्धियमुतपदतन्नः भगप्रणो जनयगो विरश्वैः भगप्रर्वर्वन्तः स्यामः उतेदानीं भगवन्तः स्यामः उदप्रबद्धोदमध्येहन्नः उदोदिधा भगवन् सूर्यश्च वयं देवानागुं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वावगः सर्वहिज्ञो हवीमे रणो भगपुरहेताववेह समद्भरा योषसो नमन्था दधिघ्रावे भषुजये भताय अर्वाचेर्नं वसुभिदं वहन्नः रसमिवाश्वाभाजिनः वहन्तोरश्वावतेर्गौमतेर्न उषासः वीरमतेर्सदमुच्छन्तु भद्राः धृतं दुहानागुं विश्वतः प्रवीणाः यूयं पादस्वस्तिभिः सदा नः योम आग्नेर्भागिरगुं सन्तमता भागुं शुगीर्षति अभागमग्नेथं कुरु मामग्नेर्भागिनं कुरु योपां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवते चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्निर्वापामायतनम् आयतनवान् भवते योऽग्नेरायतनं वेद आयतनवान् भवते आपो वाग्नेरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते वायुर्वापामायतनम् आयतनवान् भवते यो वायोरायतनं वेद आयतनवान् भवते आपो वै वायोरायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते असौ वै भवन्नपामायतनम् आयतनवान् भवते यो मुष्यतमदायतनं वेद आयतनवान् भवते आपो वा अमुष्यतमदायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते इन्द्रमावापामायतनम् आयतनवान् भवते यच्चन्द्रमसायतनं वेद आयतनवान् भवते आपो वै चन्द्रमसायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते नक्षत्राणि वापामायतनम् आयतनवान् भवते यो नक्षत्राणामायतनं वेद आयतनवान् भवते आपो वै नक्षत्राणामायतनम् आयतनवान् भवते एवं वेद योपामायतनं वेद आयतनवान् भवते अग्न्यो वापामायतनम् आयतन
जन्यत्रायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद प्रत्येव तिष्ठते राजाधिराजाय प्रतीयदाहिने नमो वयं वै श्रवणाय कुर्महे तमेकामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशो हरेण नाकं निहितं गुहायां बिभ्राजते यतयोऽभिशन्ति वेदान्तविज्ञानसुनिश्चितार्था संन्यासयोगात् यतयः शुद्धसत्त्वाः ये ब्रह्मलोके उपरान्तकाले परामृतात् परमुच्यन्ते सर्वे नखरं विभावं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यदग्धस्थं तत्राविधखरं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य अपरस्य महेश्वरः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु आविद्विषावहै। ॐ शान्ति शान्ति शान्तिः। स्वस्ति प्रजाभ्यां परिपालयन्त्यां कायेन मार्गेण महीं महिषाः गो ब्राह्मणेभ्यः शुभमस्तु नित्यं समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु। ॐ शान्ति शान्ति शान्तिः। श्रीगुरुभ्यो नमः। हरिः ओम्। शरणं परमपावनं सर्वसायिनं गजाननं गणेश शरणं परमपावनं सर्वसायिनं गजाननं गणेश शरणं परमपावनं सर्वसायिनं गजाननं
बोलो साई नाम बोलो साई श्याम घन श्याम हरे बोलो नाम बोलो साई श्याम घन श्याम राम नाम बोलो साई नाम बोलो साई श्याम घन श्याम हरे बोलो नाम बोलो साई नाम बोलो साई श्याम घन श्याम समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु समस्त लोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।